ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಕುಜದೇವರ ಅಂದರೆ ಮಂಗಳ ಗ್ರಹ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಕಾರ್ತಿಕ ಮಾಸದ ಎಲ್ಲ ದಿನಗಳಲ್ಲಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಕುಜದೋಷದಿಂದ ತುಂಬಾ ಬೇಗ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ, ವ್ಯಾಪಾರದಲ್ಲಿ ಅಭಿವೃದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಕೆಲಸ ಕಾರ್ಯಗಳಲ್ಲಿ ಬರುವ ಅಡೆತಡೆಗಳು ದೂರವಾಗುತ್ತವೆ. ಜೊತೆಗೆ ಆರೋಗ್ಯ ರಕ್ಷಣೆಯೂ ಆಗುತ್ತದೆ. ಮಂತ್ರವನ್ನು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಉಬ್ಬಸ ರೋಗ ಇರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಒಂದು ಲೋಟ ಹಾಲಿಗೆ 3 ಅಥವಾ 4 ಬೆಳ್ಳುಳ್ಳಿಯ ಎಸಳನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಕುದಿಸಿಕೊಳ್ಳಿ. ನಂತರ ಹಾಲಿನಿಂದ ಬೆಳ್ಳುಳ್ಳಿಯ ತೊಳೆಗಳನ್ನು ತೆಗೆದು ಅದನ್ನು ಸೇವಿಸಿ. ಇದನ್ನು ಪ್ರತಿದಿನ ಸೇವಿಸುವುದರಿಂದ ಉಬ್ಬಸ ರೋಗ ಹೆಚ್ಚಾಗುವುದಿಲ್ಲ ಮತ್ತು ಕ್ರಮೇಣ ಗುಣಮುಖವಾಗುತ್ತಾ ಬರುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಕುಜದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ ಯಃ ಪಠೇತ್ ಸತತಂ ನರಃ. ರಕ್ತಮಾಲ್ಯಧರೋ ಹೇಮಾ ಕುಂಡಲೀ ಗ್ರಹನಾಯಕಃ ನಾಮಾನ್ಯೇತಾನಿ ಭೌಮಸ್ಯ। यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमाकुण्डलीग्रहनायकः। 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 नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमाकुण्डलीग्रहनायकः। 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 नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः। रक्तमाल्यधरो हेमा कुण्डलीग्रहनायकः। नामान्येतानि भौमस्य यः पठेत् सततं नरः।